ஸ்ரீ குருபியோ நமக. அனைவருக்கும் நமஸ்காரம். நமது பாபங்களையெல்லாம் போக்கி மகா புண்ணியம் தரும் நாள் ஏகாதசி. இந்த அற்புதமான தினத்தில் அனைவரும் அவசியம் சொல்ல அல்லது கேட்க வேண்டிய ஸ்ரீமத் பாகவத புராணம் 6வது ஸ்கந்தம் 8வது அத்தியாயத்தில் ஸ்ரீ சுகபிரம்மம் பரீட்சித் மகாராஜாவுக்கு கூறிய விஸ்வரூபனால் இந்திரனுக்கு உபதேசிக்கப்பட்ட மிக மிக சக்தி வாய்ந்த ஸ்ரீ நாராயண கவச்சம் பாராயணம் செய்யலாம். இது இந்திரனுக்கு மூவுலக ஐஸ்வர்யங்களையும் கொடுத்தது போல் இதை கேட்போருக்கு சகல ஐஸ்வர்யம் தரவல்லது. மனிதனுக்கு கற்றுக் கொடுக்கப்பட்ட முதல் கவச்சங்களில் ஒன்று. கண்ணுக்கு தெரியாத எதிரிகளிடமிருந்தும் நம்மை பாதுகாக்கும் ஒரு அற்புத கவச்சம். இந்த கவச்சத்தை சொல்பவர்கள் கேட்பவர்கள் எல்லா சூழ்நிலைகளிலும் எல்லா நேரங்களிலும் எல்லா திசைகளிலிருந்தும் பகவான் விஷ்ணுவின் பல்வேறு அவதாரங்கள் மற்றும் ஆயுதங்களால் பாதுகாக்கப்படுவார்கள். மற்றும் இதை சொல்வதால் பகவானின் அனைத்து அவதாரங்களையும் ஸ்தோத்திரம் செய்த பலனும் கிட்டும். அவர்கள் இதுவரை செய்த அனைத்து பாபங்கள் நீங்கி மகா புண்ணியம் பெறுவார்கள். அவர்கள் இந்த உலகில் வாழும் போதும் சுகம் பெற்று இறுதியில் விஷ்ணு லோகமும் பெறுவார்கள். விஸ்வரூபனால் இந்திரனுக்கு உபதேசிக்கப்பட்ட இந்த ஸ்ரீ நாராயண கவச்சத்தை சித்தி செய்து கொள்பவனை முக்காலமும் காக்கவல்லது. ரிண ரோக தோஷ பாப நிவர்த்தியாகவும் ஐஸ்வர்யம் தரவல்லதாகவும் உள்ளது இந்த நாராயண கவச்சம் என்பதாக இந்த ஸ்தோத்திரம் சொல்கிறது. நாம ஸ்தோத்திரத்தை பார்க்கலாம். ஸ்ரீ நாராயண கவச்சம். ஓம் கணேசாய நமஹ. ஓம் நமோ நாராயணாய. ஓம் நமோ நாராயணாய. அத ஸ்ரீ நாராயண கவச்சம். ராஜோவாச்ச யயா குப்தः சஹஸ்ராக்ஷக சவாஹான் ரிபுசைனிகான் கிரீடன்னிவ விநிர்ஜித்ய த்ரிலோக்யா புபுஜே ஸ்ரீயம் भगवंस्तन्ममाख्याहि वर्म नारायणात्मकं यथा तथा यिनः शत्रून् येन गुप्तो जयन् मृदे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माह तदिहैकमनाशृणु। विश्वरूप उवाच दौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भय आगते पादयोर्जानुनोरुर्वोर्उदरे हृद्यतोरसि मुखे शिरस्यानुपूर्व्यात् ओङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमतापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तम् अङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमणुमूर्धनि शकारं तु भ्रुवोर्मध्ये नकारं शिखया दिशेत् वेकारं नेत्रयोर्युज्यान् नकारं सर्वसन्धिषु मकारमस्तमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं पडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति। आत्मानं परमं ध्यायेद्ध्येयं षट्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरिर्विद्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतकेन्द्रपृष्ठे दरारि चर्मासि गदेषु चाप पाशान् ददानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः केवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पाया नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतंश्च गर्भाः रक्षत्वसौ माध्वनि यज्ञकल्पः। स्वदंश्रयोन्नीतधरो वराहः। रामोद्रिकूटेष्वत विप्रवासी स लक्ष्मणो व्यात् भरताग्रजोऽस्मान्। मामुग्रधर्माद् अखिलात् प्रमादान् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादतयोगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवादयशीर्षा मां पति देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात्। धन्वन्तरिर्भगवान् पात्वपत्याद् द्वन्द्वाद्भयादृषभो निर्जितात्मा। यज्ञश्च लोकादवदाञ्चनान्तात् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाषण्डगणप्रमादात्। कल्किः कलेः कालमलात् प्रपातु धर्मावणायोरुकृतावतारः। मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गवमातवेणुः। नारायणः प्राज्ञ उदात्तशक्तिः मध्यन्दिने विष्णुररीन्द्रपाणिः। देवोपराग्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां। दोषे हृषीकेश उतार्धरात्रे निशीतये कोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाति विश्वेश्वरो भगवान् कालमूर्तिः। चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्तात् भगवत्प्रयुक्तं। दन्दग्धि दन्दग्धि अरिसैन्यमाशु कक्षं यथा वात सकोहुताशः। गदेशनिस्पर्शन विस्फुलिङ्गे निष्पिण्डि निष्पिण्डि अजितप्रियासि। कूष्माण्डवैनायकयक्षरक्षो भूतग्रहां चूर्णय चूर्णयारीन्। त्वं यातु दानप्रमथप्रेतमातृः पिशाच विप्रग्रह घोरदृष्टीन्। धरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनूरेर्हृदयानि कम्पयन्। त्वं तिग्मदारासि वरारि सैन्यमेष प्रयुक्तो मम छिन्दि छिन्दि। चक्षुंषि चर्मं च चन्द्रचादय द्विषामगोणां हर पापचक्षुषां। यन्नो भयं ग्रहेभ्यो भूतकेतुभ्यो नृभ्य एव च। सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव च। सर्वान् एतानि भगवन्नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः। रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनस्वनामभिः। सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः। बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्चयत्। सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः। यतैकात्म्यानुभावानां विकल्परहितः स्वयं। भूषणायुधलिङ्गाख्या दत्ते शक्ति स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः। पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षु ऊर्ध्वमदः समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रकापयल्लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः। मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यस्यञ्जसायेन दंशितोऽसुरयूथपान्। एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते। न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित्। इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ समरुदन्वणि। तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिः वृतो यत्र द्विजक्षयः। गगनायपतत् सद्यः सविमानो ह्यवाक्षिराः सवालकिल्यवचनादस्तेन्यादाय विस्मितः। प्रास्य प्राचि सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः। तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपा चतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृदे सुरान्। इति श्रीमद्भागवत महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे श्रीनारायणवर्मकथनं नामाष्टोऽध्यायः। श्रीनारायणकवचं सम्पूर्णं। श्रीगुरुभ्यो नमः। हरिः ओम्।